कुर्वन्तु इति। धीरज मैठाणी महाभागाः। वागीशाद्या सुमनसा सर्वार्थानामुपक्रमे यं नत्वा कृतिकृत्या स्युस्तं नमामि गजाननम्। तं नमामि गजाननम्। अद्य उत्तरप्रदेश संस्कृत संस्थानेन सञ्चालितायाः ऑनलाइन प्रशिक्षण एवं पाठ्यक्रम निर्माण योजनायाः अन्तर्गतानां सद्यस्क भाषा शिक्षण कक्षाणां परतया समायोजिते अस्मिन् प्रेरणासत्रे भवतां सर्वेषां सर्वासां च हृद्यं स्वागतम् अभिनन्दनं च। अद्य अस्माकं महत् सौभाग्यं यदस्मिन् सत्रे मैनपुर जनपद वास्तव्य आचार्य लव शुक्ल महोदय समागता वर्तते। श्रीमन्तः आचार्याः तावत् सोनभद्रस्थ जनपदे डीएवी महाविद्यालये पञ्चवर्षाणि अध्यापनं कार्यं विधाय साम्प्रतं राष्ट्रस्य राजधान्यां स्थिते एकस्मिन् राजकीय विद्यालये संस्कृतस्य सेवां कुर्वाणाः विद्यन्ते। एतत् एषः महोदयस्य औपचारिकः परिचयः। एतदतिरिच्य संस्कृतसेवायां महोदय बहुत्र व्यापृतः भवति। अस्माकमेव संस्थानस्य एका तत्र संस्कृतप्रतिभान्वेषण इति योजना वर्तते। तत्रापि महोदय प्रबन्धकरूपेण महान् कार्याणि साधितवान्। श्रीमतां तावत् संस्थानपरतया सत्रस्यास्य समायोजकानां परतया हृद्यं स्वागतम् अभिनन्दनं च व्याहरामि। एतस्मिन्नेव क्रमे सत्रस्यास्य तकनीकी माध्यमेन या सञ्चालनं करोति संस्कृत प्रतिभा खोज इत्यस्यां योजनायां निर्णायकरूपेण कार्यं साधयति। सत्रस्यास्य प्रबन्धकानां निवेदकानां नेतृत्वं निर्वहति तादृशी डॉक्टर स्तुति गोस्वामी। तदीयमपि हृद्यं स्वागतम् अभिनन्दनम्। सत्रमिदं कुशलतया यः सञ्चालयति सर्वदेव संस्कृतसेवायां निमग्ना भवति तादृशी मीनाकुमारी महोदया अपि सादरम् अभिनन्द्यते। गणेश पंचरत्न वंदनया मंगलाचरणं विधाय या शुभारंभं कृतवती तादृशी कल्पना कोपे महोदया, अथ च अनुराधा कात्यायन महोदया, सुषमा अग्रवालः एतेषामपि प्रतिभागिनां हृद्यं स्वागतम्। अस्मिन्नेव ये योजकाः अस्माकं प्रशिक्षकाः विद्यन्ते तेषु सिद्धार्थनगर वास्तव्या संस्कृत भाषा शिक्षणे अत्यन्तं प्रवीणा श्रीमती अनीता वर्म महोदया, अथ च संस्कृत दीपं सदैव प्रज्वालयन्ती संस्कृत सेवायां तत्परा श्रीमती दीपमाला महोदया अपि अत्र विद्यते। तदीयमपि हार्दिकं स्वागतम् अभिनन्दनं व्याहरामि। सर्वदेव नूतनं ज्ञानं प्राप्तुं प्रयतमानः अस्माकमेव अत्यन्त आत्मीय प्रशिक्षक विष्णुकुमार पाठक महोदय अपि अस्मिन् गणे वर्तते। तदीयमपि हृद्यं स्वागतम् अभिनन्दनं व्याहरामि। अथ च अस्माकं गृहे गृहे संस्कृतम् इत्यस्याः योजनायाः प्रदेश समन्वयक डॉक्टर अनिल गौतम महोदय अपि अत्र दृश्यते। महोदयस्यापि अस्मिन् सत्रे स्वागतं व्याहरामि। भवताम् उपस्थित्या इदं सत्रं गौरवं प्राप्नोत्। एतेषामेव येषां प्रशिक्षकाणां नामानि उच्चारितवान्
तेषां ये शिक्षार्थिनः अत्र विद्यन्ते तेषां सर्वेषामपि एकतन्त्रेण प्रणतिपूर्वकम् अहं सादरम् अभिनन्दनं व्याहरामि। वस्तुतः इयं योजना उत्तरप्रदेशस्य कश्चन विशेषः उपक्रमः, यस्य मुख्यं प्रयोजनं संस्कृतभाषायाः प्रचारः एव न, अपि तु संस्कृतम् अस्माकं दैनन्दिनजीवने व्यावहारिकरूपेण प्रतिष्ठिता भवेत्। तदर्थम् इयं योजना विशिष्यते। योजनायाः अन्तर्गतं वयं प्रत्येकस्मिन् गृहे संस्कृतभाषायाः वातावरणं निर्मातुं प्रतिबद्धाः स्मः। परिवारस्य सदस्याः नित्यजीवने लघुवाक्यानि प्रयुञ्जमानाः संस्कृतेन संवादं कुर्युः। संस्कृतवार्तालापशिबिराणां समायोजनं भवेत्, यत्र जनाः सरलवाक्यानां प्रयोगं ज्ञात्वा आत्मविश्वासेन संस्कृतं भाषितुं शक्नुयुः। इत्येतदेव प्रयोजनं समादृत्य इयं योजना प्रवर्तते। केवलं भाषाज्ञानम् एव न, अपि तु संस्कृतसंस्कृत्या सह सम्बन्धः अत्र संस्थाप्यते। यथा अत्र गणेशपञ्चरत्नस्तुत्या अस्माभिः सर्वैरपि ज्ञातं, श्लोकाः, गीतानि, सुभाषितानि च गृहे गृहे अभ्यसेरन् एतेन संस्कृतभाषायाः माधुर्यं, संस्कृतेः गौरवं जनाः अनुभवेयुः। योजना केवलं शास्त्रीय संस्कृतपर्यन्तं सीमिता नास्ति इयम्, अपि तु दैनन्दिनजीवने प्रयुञ्जमानं व्यावहारिकं संस्कृतमपि प्रोत्साहते। तो एवं संस्कृतमयं जीवनं प्रतिष्ठापयितुम् इयं योजना विशेषेण उत्साहेन अस्माकं सर्वैरपि प्रशिक्षकैः सञ्चाल्यते। अस्मिन् सत्रे श्रीमन्तः ये अद्य अस्माभिः माता सौभाग्येन प्राप्ताः सन्ति, तेषां योगदानं न केवलं अस्मिन् प्रेरणासत्रे विद्यते, अपि तु अस्माकम् अपरा या योजना अस्ति संस्कृतप्रतिभा खोज इति नाम्ना प्रथिता, तत्रापि महोदयस्य महन्तं योगदानं समवाप्य वयं सर्वेपि धन्यताम् अनुभवामः। भारतीयसंस्कृते संस्कृतिज्ञानयोः मूलस्रोतः संस्कृतमिति आधुनिकशिक्षाव्यवस्थायां तु या शनैः शनैः उपेक्षिता दृश्यते। तो विद्यार्थिषु नूतनभाषाणां, नवानां च विषयाणाम् आकर्षणेन ते संस्कृताध्ययनं परित्यजन्ति। फलतः अस्य भाषायाः महत्त्वं नित्यं ह्रासं प्राप्नोति। एतादृशे कठिनसमये उत्तरप्रदेश संस्कृतसंस्थानस्य संस्कृतप्रतिभा खोज नामिका प्रतियोगिता, या लव शुक्ल सदृशानां महोदयानां सहयोगेन सञ्चाल्यते, सा नूतनशक्तिकरणरूपेण समुत्थिता वर्तते। सा केवलं विद्यार्थिनां प्रतिभायाः प्रदर्शनाय एव न, अपि तु संस्कृतभाषायाः पुनर्जीवनाय सशक्तं प्रयत्नोऽपि विद्यते। अस्य आयोजनस्य प्रारम्भे भारतदेशे संस्कृताधारिता प्रतियोगितानां स्थितिः अत्यन्तं नैराश्यजन्या आसीत्। विद्यालयेषु संस्कृतं केवलं वैकल्पिकरूपेण गण्यते स्म, किन्तु एषा परिस्थितिः अवसररूपेण स्वीकृता, विस्तृतयोजना विन्यस्तीकृता अस्माकं प्रशासनिक अधिकारिणा श्रीमता जगदानंद झावर्येण। सर्वेषु जनपदेषु मण्डलेषु जालं विस्तीर्य संस्कृतबीजस्य प्रसारणं कृतं। योजनायाः पारदर्शितायै विशेषा जालपुटा निर्मिता। आवेदनं, परीक्षातिथयः, परिणामः, निर्देशः सर्वे ऑनलाइन रूपेण तत्र समुपलब्धाः। ग्रामीणक्षेत्रेषु अपि सुलभतया उपयोगाय पटलः सरलः कृतः। तो आदौ सर्वदुर्बलता अंतर्जाल बाधा दत्तांश सुरक्षायाः समस्या समुत्पन्ना, किन्तु प्रशिक्षकेण तदानीन्तन समस्या अपरता। तो आयोजनमिदं विविधरूपेण निवेशितं। गीता प्रतियोगिता, भाषणं, सामान्यज्ञानं, श्रुतलेखं, ग्रन्थानां कण्ठस्थीकरणं,
इत्येतत् सर्वं तत्र समायोजितं। तस्मिन् अस्माकम् अद्यतन सत्रस्य मुख्यवक्तॄणां श्रीमतां शुक्लमहोदयानाम् अत्यन्तं तत्र सहयोगः विद्यते। पुनः भवतः कृते अस्मै पुरुषार्थाय हार्दिकानि अभिनन्दनानि वयं व्याहरामः। यथा अस्माकम् अस्य प्रेरणासत्रस्य अद्यतनं शीर्षकं विद्यते यत् संस्कृते आजीविकानाम् अवसराः। संस्कृतभाषा केवलं प्राचीन भारतीय संस्कृते आधारः एव नास्ति, अपि तु अद्यतनयुगस्यापि नूतनद्वाराणाम् उद्घाटनम्। अद्यतनयुगस्य नूतनद्वाराणि उद्घाटयति इदं संस्कृतम्। अद्य वैश्विकरणकाले लोकाः न केवलं सांस्कृतिकगौरवाय संस्कृतम् अधीयन्ते, अपि तु व्यावसायिकजीवनस्य विविधक्षेत्रेष्वपि अस्य उपादेयतुं दृश्यमानमिति आधृत्य प्रवर्तन्ते। तत्र शिक्षाक्षेत्रे संस्कृतस्य अध्यापनम्, अनुवादकार्यं, पाण्डुलिपीनां संशोधनम् इत्येतेषु अपारक्षेत्रेषु विश्वविद्यालये महाविद्यालयेषु च संस्कृतशिक्षकाणाम् आवश्यकता निरन्तरं प्रवर्तते। अनुसन्धानक्षेत्रं यदा वयं पश्यामश्चेत् आयुर्वेदे, योगे, ज्योतिषे, गणिते, वास्तुशास्त्रे असंख्याः संस्कृतनिष्ठाः ग्रन्थाः विद्यन्ते। तेषाम् आधुनिकपरिप्रेक्ष्ये का उपादेयता इत्येतद् विषयमाधृत्य अपि अनेकानि क्षेत्राणि तत्र श्रेष्ठानि भवन्ति संस्कृतं व्यावसायिकरूपेण कर्तुम्। आधुनिकसञ्चारमाध्यमेष्वपि संस्कृतस्य उपयोगः दरीदृश्यते। वार्तापत्रादिषु, आकाशवाणी, दूरदर्शनम् इत्यादिषु नूतनेष्वपि माध्यमेषु संस्कृतवाचकानां, लेखकानां बहवः अवसराः तत्र समुत्पद्यन्ते। अन्ताराष्ट्रीयस्तरे अपि 20-100 देशे संख्यकेषु देशेष्वपि संस्कृतस्य कार्यं विद्यते। तत्रापि जनानां महती अपेक्षा विद्यते। इत्येतान् सर्वान् अपि अंशान् समाधृत्य सेप्टेम्बर् मासीयेषु समायोज्यमानेषु प्रेरणासत्रेषु अयं विषयः समुपस्थापितः। अत्र बहूनां विदुषां वयं वचनं पाथेयरूपेण स्वीकृत्य पुनः तन्निमित्तम् अस्माभिः किं कर्तुं शक्यते इत्येतत् उद्दिश्य सत्रेऽस्मिन् एषः विषयः समुपस्थापितः। पुनः अन्ते अहम् एकेन पद्येन तावत् अभिनन्दनं व्याहृत्य विरन्तुम् इच्छामि। लवशुक्लो नेन पुर्यां जातो विद्यानिधि शुभः, काश्यां लब्ध्वा चाचार्यं शिक्षाशास्त्रपि सशकृत्, सोनभद्रेऽध्यापयत् पूर्वं 5 वर्षाणि निष्ठया, अद्य राजधानीस्थे विद्यालये सेवां करोति बुधः। भवतां हृदयम् अभिनन्दनं। प्रेरणासत्रे लवशुक्ल प्रवक्ता प्रेरणानिधि शिक्षयन् साधकान् सर्वान् दीपयत्याशयामनः। तकनिक्यां स्तुतिगोस्वामी लेखन फलकादिषु यथा योग्यं समारंभे यशो अस्य संप्रवर्धते। मीना कुमारी सत्रे तु संचालनं करोति या तस्या स्वरेण सौम्येन हर्षयन्ति समागताः। कल्पना गणपत्यर्थं गायति स्तोत्रमादरात्, अनुराधा च गीतिकां संस्थानस्य प्रवर्तयेत्। सुषमा स्वागतगीतेन हृदयानन्दकारिणी, अनिता वर्मणा शेषे कृतज्ञतां निवेदयेत्। दीपमाला पठेत् शान्तिं मन्त्ररूपेण पावनीं, वार्तालेखं विस्तृतं कुर्याद् विष्णुपाठकः शुभम्। सर्वे मिलित्वा प्रगृह्णन्ति चित्राकर्षणकर्म च, चलचित्रलेखने सर्वं यथायोग्यं परिकल्पयेयुः। इत्येतानि पत्राणि विनिवेद्य भवतां सर्वेषामपि अस्य सत्रस्य मुख्यातिथिसहितानां हृदयम् अभिनन्दनं, स्वागतं, नमो वाक्, धन्यवादाः।
धन्यवादाः भवतेः बहुशः धन्यवादाः महोदयः सविस्तरेण अस्मान् संस्थानस्य विषये तत्रत्य योजनाविषये पुनः अस्माकं सर्वेषां गुणानां विषये पङ्क्तिमाध्यमेन महोदयः प्रबोधितवन्तः अतः महोदयानां बहुशः धन्यवादं व्यवहरामि। इदानीं समागतानां स्वागतं वयं स्वागतगीतमाध्यमेन कुर्मः अतः तदर्थमेव अहं सुष्मा अग्रवाल भगिनीम् आह्वयामि। भगिनी आगत्य स्वागतगीतं प्रस्तौतु इति। जी महोदया, नमो नमः, सर्वेभ्यः नमो नमः, धन्यवाद।